श्रीगुरुभ्यो नमः। हरिः ओम्। नेत्रजन्यः विष्णुवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविन्दाय नमः, विष्णवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, वामनाय नमः। शेषराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, जङ्कृष्णाय नमः, वासुदेवाय नमः, पंचमाय नमः, नकुलाय नमः, पुरुषोत्तमाय नमः, अदोक्षिताय नमः, नरसिंहाय नमः, चिताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, श्रीकृष्णाय नमः, श्रीकृष्णपरब्रह्मणे नमः। कृष्णगोत्वशाचः ये देवं बालकाः ये तेषां विरोधिनां ब्रह्मकर्मसमारभे त्वं भोः ॐ भुवः ॐ स्वः ॐ महः ॐ दिनः ॐ तपः ॐ सत्यम् ॐ दशगरुडे अञ्जं भर्गो दिवसं देवयनः प्रचोदयात्मा पूज्यतिरसं सम्भ्रं हवहर्भवस्वरम्। श्री भगवदाज्ञया भगवत्रीत्रिशुभे सवने द्वितीयमुहूर्ते श्री महाविष्णुराज्ञया वर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतन्त्रे कलियुगे प्रथमपादे जम्बोद्वीपे भरद्वाजस्य भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन श्रीप्लवनामसंवत्सरे स्वपक्षे सुभदितो स्ववासरे सुवर्णक्षेत्रे सुयोगे शुभकरण एवं विशिष्टायामस्यां सुभदितोस्य यजमानस्य गोत्रस्य नामस्य गौतमस्य गोपालाचलस्य सत्यावतिनामस्य यामिनीनामस्य धामिनीनामस्य सह कुटुम्बानां गौतमस्य अनिरामाचलस्य लक्ष्मीनरसिंहनामस्य सह कुटुम्बानां गौतमस्य कृष्णमाचलस्य सूर्यवाणीनामस्य ऐश्वर्यानामस्य हेमन्तनामस्य सह कुटुम्बानां ब्रह्मर्षिवत्रस्य अमरदेवनामस्य कल्याणनामस्य मध्याह्नामस्य अक्षतरक्षणां सह कुटुम्बानां जनादेवत्रस्य अशोकचार्यनामस्य लक्ष्मीबाईनां सन्तोषकुमारनामस्य नवज्योतिनामस्य कार्तिकेयानामस्य भानुप्रियानामस्य स्वातिनामस्य सहकुटुम्बानाम् उपनयनपात्रस्य अशोक यादवनामस्य रूपालीनामस्य कौशिकनामस्य तुरल यादवनामस्य सहकुटुम्बानां सवर्णसपत्रस्य नवमूर्तिनामस्य वैशाल्यानां सहकुटुम्बानां पालकुलपत्रस्य वेङ्कटरमणानां श्रीजीवनं साईमास्टरं साईमर्दनां सहकुटुम्बानां श्रीधारगोत्रस्य नारायणानामस्य अन्नपूर्ण शिशान्तिं कृष्णनारायणां सहकुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डस्य अवमानं साईरेड्डस्य साईप्रीतमरेड्डं सहकुटुम्बानां वेङ्कटरमणगोत्रस्य शरत्चन्द्ररेड्डं सुप्रियानंद भगवान् रेड्डं शोभानं सहकुटुम्बानां विवेकानंद सहकुटुम्बानां वर्धनगोत्रस्य हर्षवर्धन रेड्डिनामस्य मनोजनामस्य मणिषानामस्य नरसिंहारेड्डिनामस्य हिन्दुमतीनां सहकुटुम्बानां चाणक्यानसगोत्रस्य श्रीशैलनामस्य विजयलक्ष्मणामस्य श्रीकान्तनामस्य कनौशानामस्य वर्धिकानां श्रीनाथं श्रवन्तीनां सहस्रं सहकुटुम्बानां कश्यपगोत्रस्य उदयशेषिनां सूर्यनामस्य विकासनामस्य अभिषेकनां सहकुटुम्बानां शेषनागोत्रस्य महिपालरेड्डस्य मन्दिरनामस्य विष्णुरेड्डस्य कवितानां सहकुटुम्बानां सौरशेखरगोत्रस्य वामाचार्यनामस्य सुजातानामस्य कृष्णानामस्य बालाजी वेङ्कटनामस्य सहकुटुम्बानां धामेर्लगोत्रस्य वेङ्कटरमणानामस्य आनन्दलक्ष्मीनां सहकुटुम्बानां अपवंशगोत्रस्य वंशीकृष्णस्य शिवलानां सहकुटुम्बानां वैद्यमहर्षगोत्रस्य विजयकुमारनामस्य कल्याणनामस्य विष्णुवादिकानां जुवान्सूर्यानां सहकुटुम्बानां उभयसत्यगोत्रस्य विकासनामस्य पावनानामस्य लक्ष्मीनामस्य वैभवानां सहकुटुम्बानां अक्षत्रगोत्रस्य भागशङ्करनायकं सनितनायकं च रवियामनायकं च अनितनायकं सहकुटुम्बानां दुर्लुपारगोत्रस्य मल्लेशनामस्य नागमणिनामस्य परमेश्वरनामस्य साहित्यनामस्य माधवनां सहकुटुम्बानां पीपलगोत्रस्य नागवेङ्कटसन्दीपनामस्य मोनिकानामस्य ज्ञानजगन्नामस्य वेङ्कटरामनामस्य श्रावणनामस्य सहकुटुम्बानां क्षणकुलगोत्रस्य नरेशानामस्य नागराजनामस्य मनीषानां सात्विकानामस्य मल्लिकानामस्य मनम्मनां सहकुटुम्बानां पैडुपालगोत्रस्य बाबुरानामस्य शिवकुमारनामस्य कृष्णकिरणनामस्य विनय कार्तिकनामस्य दीप्तिमारनामस्य कियानामस्य रोहितानां सहकुटुम्बानां वसुमेरगोत्र सत्यनारायण चंद्रकरान नवीन कुमार सुनीता सहर्षण लक्ष्मीनारायण सहकुटुम्बानां यागोत्रस्य मोहन
वेणुगोपालस्य वारणस्य ऋषिकेशस्य कुटुम्बानां धर्मवर्गस्य वेणुगोपालस्य उमादेवनस्य हर्षवर्धनस्य हरिवर्धनस्य कुटुम्बानां सुब्रह्मण्यस्य शिवप्रसादस्य स्वातिनस्य सौरतेजनस्य सुपराणस्य वेंकटरामन सहकुटुम्बानां भारतवर्गस्य फणितानस्य शेषनस्य वेंकट श्रीकान्तस्य सहकुटुम्बानां कौण्डिन्यवर्गस्य नरेंद्र गौनस्य निधन शशिधरगौन सतीश गौनस्य सुधीरगौन आदित्य गौनस्य कृतिकानस्य विनय कुमार गौनस्य अवंतिकानस्य सहकुटुम्बानां कौण्डिन्यवर्गस्य श्रीधर गौनस्य राधिकानस्य सौम्यानस्य विजयसाई गौनस्य राज्यानस्य सहकुटुम्बानां कौण्डिन्यवर्गस्य नागभूषण गौनस्य स्वरूपिणस्य साहित्य गौनस्य दलितानस्य सहकुटुम्बानां जगदाभरणगोत्रस्य वेंकटरमणमूर्तिनाम्नि चरणनाम्निस्य फल्गुणानां सहकुटुम्बानां नामाभिगत सञ्जितनाम्निस्य श्रावणनाम्निस्य जयन्तानां सहकुटुम्बानां वाष्मनामनसोत्रस्य नागराजनाम्निस्य श्रीलतानाम्निस्य शिवकुमारनाम्निस्य आकाङ्क्षानां सहकुटुम्बानां रविकुलगोत्रस्य चन्द्रमणस्य बकुलदेवनस्य वृद्धनाम्यस्य पुष्पानां निर्गुणां धर्मनां नागशवर्धस्य शान्तिस्वरूपपात्रनाम्यस्य प्रवादिनां सहकुटुम्बानां यदुकुलगोत्रस्य ईश्वररामस्य सत्यवतीनाम्यस्य लोकेशनाम्यस्य अनितानाम्यस्य गुणचरणाम्यस्य मिहिरानाम्यस्य किशोरनाम्यस्य श्रीलतानाम्यस्य निखिलानाम्यस्य निकितानाम्यस्य गान्धीनाम्यस्य नेतुनाम्यस्य हृदयश्रीनां सहकुटुम्बानां कौण्डिन्यवर्गस्य नागराजनाम्यस्य सीतानाम्यस्य रत्नानां सायरक्षितानां सहकुटुम्बानां मातृस्पत्रस्य सूर्यनारायणमूर्तिनाम्यस्य करुणश्रीणां सहकुटुम्बानां मुक्तिनगरस्य शिवशङ्करेणाम्यस्य दोषाणाम्यस्य सायिष्ठानाम्यस्य अभिननां सहकुटुम्बानां कुलगर्भस्य पवनकुमारनाम्यस्य पद्मावती कृण्मयां सान्यानां सहकुटुम्बानां महाराष्ट्रस्य किरणकुमारनाम्यस्य प्रियांकानाम्यस्य इक्षितानाम्यस्य जयरामवर्धन सहकुटुम्बानां दक्षिणमहाराष्ट्रस्य शङ्करनाम्यस्य लक्ष्मीदेवीनाम्यस्य मनोहरनाम्यस्य भानुदेवनाम्यस्य मिहिरानाम्यस्य गौतमनाम्यस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतानन्दं सुवर्णं संवेदानं जलितानं सहकुटुम्बानां वार्धदेशगोत्रस्य साम्बशिवदीपकनाम्यस्य हेरदनाम्यस्य श्रावणश्रुतिनाथस्य प्रभारीणां सहकुटुम्बानां प्रतिष्ठामहाराष्ट्रगोत्रस्य सायदिनेशनाम्यस्य श्रावणानां श्रीहानां सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहनरावनां श्रीरङ्गनाथस्य साईकृष्णानां प्रीतिनां सहकुटुम्बानां चन्द्रकुलगोत्रस्य सन्तोषकुमारराव रजितानां वेङ्कटरमणां सहकुटुम्बानां गौतमगोत्रस्य पट्टाभिरामाशरणस्य माधवानां सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रनाम्यस्य रामानिरणां सहकुटुम्बानां मार्गस्वत्रस्य एयं वंशनस्य लक्ष्मीदेवनां लक्ष्मीलक्ष्मणं सहकुटुम्बानां निरोधगोत्रस्य रवीन्द्रनाथस्य सुभाषण निहारगारनाम्यस्य कार्तिकरटनाम्यस्य रामसौभारनाम्यस्य नागरक्षणं सहकुटुम्बानां शमशिवगोत्रस्य मनोजनाम्यस्य विशालं सहकुटुम्बानां काश्मीरगोत्रस्य प्रवीणकुमारनाम्यस्य उमानाम्यस्य ऋत्विकनाम्यस्य मानसनां सहकुटुम्बानां मुत्तम्पेटगोत्रस्य सरोजिनीबाईनाम्यस्य भाग्यानाम्यस्य श्रीनिवासनाम्यस्य कवितानाम्यस्य सिद्धार्थनां सहस्रनां सहकुटुम्बानां सोमराजगोत्रस्य इन्द्राबाईनाम्यस्य मोहन शिवकुमारनाम्यस्य ज्योतिनाम्यस्य अभिषेकनां सहकुटुम्बानां पुलिगोत्रस्य राजेन्द्रनाम्यस्य निर्मलानां सतीशां प्रणेशां सहकुटुम्बानां पुरुषगोत्रस्य अभिषेकां रेणुकानाम्यस्य अथितिनाम्यस्य रेयांशां सहकुटुम्बानां भारतगोत्रस्य दत्तिशां समानांस्य विनायकां सहकुटुम्बानां
मार्कण्डेयवर्गस्य श्रीकान्तान्यस्य महेश्वरानन्दस्य अच्युतानन्दस्य हर्षानन्दस्य हरकुटुम्बानां सोलोलवर्गस्य विश्वनाथ प्रताप यादवानन्दस्य सत्यनारायणस्य श्रेयांसस्य दीक्षयानन्दस्य हरकुटुम्बानां पद्मनाभवर्गस्य अशोककुमारानन्दस्य शरदानन्दस्य हरीश्रामस्य विष्णुरानन्दस्य सद्यानन्दस्य हरकुटुम्बानां पाण्डववर्गस्य बालकृष्णानन्दस्य मंजुनानन्दस्य नीरदानन्दस्य यशनानन्दस्य मेधस्नानन्दस्य देवानन्दस्य हरकुटुम्बानां वडवर्गस्य सत्यवतीनन्दस्य मणिकुमारानन्दस्य श्रीवर्णनन्दस्य निष्कानन्दस्य अर्जुननन्दस्य पार्थसारथनन्दस्य रमेशवर्धनस्य श्रीरामनन्दस्य हरकुटुम्बानां सूर्यलवद्रस्य ध्यानन्दस्य वरलक्ष्मणस्य वाणीसौन्दर्यस्य नागराजयोधनस्य हरकुटुम्बानां कुलमार्गवर्गस्य रोशनन्दस्य इन्द्रानन्दस्य अच्युतानन्दस्य निष्ठानन्दस्य हरकुटुम्बानां कन्नूरवर्गस्य साईकिरणन्दस्य प्रतिभानन्दस्य षण्मुखानन्दस्य हरकुटुम्बानां पूसलवर्गस्य नरसिंहानन्दस्य विजयलक्ष्मी चन्द्रशेखरनन्दस्य लतानन्दस्य हरकुटुम्बानां पूसलवर्गस्य वेदश्रीनाथस्य राजनचन्द्रहासनन्दस्य पुनर्नन्दस्य हरकुटुम्बानां भारतवर्गस्य रतन बालचन्द्रनन्दस्य ऐश्वर्यनन्दस्य कार्तिकेयराजनन्दस्य हरकुटुम्बानां जौननन्दस्य शंकररावनन्दस्य शोभानन्दस्य शिवकुमारनन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेश्वरानन्दस्य श्रीयानन्दस्य हरकुटुम्बानां कण्डिनिवासस्य जयरामगुणनन्दस्य राणीनन्दस्य अरुणकुमारनन्दस्य विकितानन्दस्य हर्षवर्धनन्दस्य हरकुटुम्बानां चन्द्रपालवत्रस्य हरिप्रसाद रेड्डनन्दस्य ज्योतिनन्दस्य जितेन्द्र प्रसाद रेड्डनन्दस्य विनीत प्रसाद रेड्डनन्दस्य हरकुटुम्बानां बसरामवर्गस्य जयकुमारनन्दस्य लतानन्दस्य आरोग्यानन्दस्य आर्यानन्दस्य हरकुटुम्बानां कौण्डिन्यवर्गस्य वासुवन्नन्दस्य काव्यानन्दस्य प्रणव्यानन्दस्य यशस्वीनन्दस्य हरकुटुम्बानां मरट्लवर्गस्य हनुमन्तनन्दस्य लक्ष्मीनन्दस्य पार्थानन्दस्य स्वातिनन्दस्य रुक्मिणीनन्दस्य साहित्यानन्दस्य हरकुटुम्बानां सनातनवर्गस्य रविचरणनन्दस्य लावण्यनन्दस्य दीपक्नन्दस्य पवननन्दस्य चन्द्रचरणनन्दस्य हरकुटुम्बानां सनातनवर्गस्य लोकस्यनन्दस्य शरणनन्दस्य वेदनन्दस्य जयम्मनन्दस्य हरकुटुम्बानां पुनर्नवर्गस्य कोटीश्वरवर्गस्य यशमानन्दस्य वेङ्कटसाईनन्दस्य अच्युतानन्दस्य हरकुटुम्बानां गार्गीवर्गस्य सन्ध्याराणीनन्दस्य रविनन्दस्य भास्करनन्दस्य हरकुटुम्बानां पालकैवर्गस्य सोमयानन्दस्य रूपा देवीनन्दस्य शरण्यानन्दस्य नितीशानन्दस्य दिनेशानन्दस्य हरकुटुम्बानां शोभवर्गस्य साईकिरणनन्दस्य हेमलतानन्दस्य शैलजानन्दस्य पद्मानन्दस्य हरकुटुम्बानां मधुरूपालवर्गस्य सुधाकर रेड्डनन्दस्य सरोजनन्दस्य अभिषेककृष्णानन्दस्य हरदिव्यानन्दस्य सरादेवीनन्दस्य मयूखानन्दस्य हरकुटुम्बानां टंगुटूरिवर्गस्य वरुणकुमारेणन्दस्य सुष्मानन्दस्य तन्विहानन्दस्य मदनमोहन रेड्डनन्दस्य भूलक्ष्मी देवीनन्दस्य हरकुटुम्बानां कौण्डिन्यवर्गस्य धनचक्रगौण्डनन्दस्य राजेश्वरीनन्दस्य हर्षवर्धनगौण्डनन्दस्य हरकुटुम्बानां सनातनवर्गस्य सिद्धार्थनन्दस्य प्रियदर्शनन्दस्य शोभानन्दस्य हरकुटुम्बानां मोदनवर्गस्य रामगोपालनन्दस्य श्रावणीनन्दस्य गोवर्धननन्दस्य विजयलक्ष्मीनन्दस्य हरकुटुम्बानां मार्कण्डेयवर्गस्य वेणुगोपालनन्दस्य मधुरालवर्गस्य राम गोपालनन्दस्य श्रावणनन्दस्य गोवर्धननन्दस्य विजयलक्ष्मीनन्दस्य हरकुटुम्बानां मार्कण्डेयवर्गस्य वेणुगोपालनन्दस्य वाणीश्रीनन्दस्य अनेतानन्दस्य प्रत्युषानन्दस्य सहकुटुम्बानां कुमारवर्गस्य
संस्कृतं च पद्मनाभं च राजेश्वरं समर्पणं सहकुर्माणं रवावत्रस्य रविशङ्करं च रजनं च उमामहेश्वरं च विजयलक्ष्मणं सहकुर्माणं वसिष्ठगोत्रस्य विश्वनाथ रवीन्द्रं च निर्वाणं सब्जतं सहकुर्माणं भारतगोत्रस्य वन्दनं मुद्राणं सहकुर्माणं कश्यपगोत्रस्य रमादेवां समन्दनं कुलेरणं सहकुर्माणं कौंडिन्यगोत्रस्य श्रीहरिशर भास्कर फलकशर्मणं च मीनाक्षी देवनं च यशरणं सहकुर्माणं टमुटोलगोत्र सन्तोषणं वशिष्ठं च हंसिने रेडमन प्रचेत रेडमन सहकुर्माणं कौंडिन्यगोत्रस्य वसन्तवर्णं च सायुधं दीपानं लक्ष्मीनं सावित्रीनं सहकुर्माणं मुनुगोत्रस्य वीरप्रवीणं चैतन्यं आरक्षण निर्माणं सहकुर्माणं शिवगोत्रस्य संजीव कुमार चल्लन सूर्यकुमार से कार्तिकेयन सहकुर्माणं नागेन्द्र महासुरस्य रंजित कुमार से मनीषानं से रेणुकानं से धीरानं से धोमनं से गौतम कुमारं सहकुर्माणं गौतम गोत्रस्य फणिकुमारं से सौजन्यनं से वेंकट नागरिकेशं सहकुर्माणं सूर्यकुलगोत्रस्य राजेन्द्रं से सूर्यकानं से शिवराम शतशरणं से बालाजी प्रसादं से कलावतीनं सहकुर्माणं नंदेवत्रस्य वीरवेंकटसत्यनारायणवर्धनस्य वालिनं सुविनन्दनं लक्ष्मीश्रुति अयनं सुशीलं सहकुर्माणं सृजनवर्मानस्य लक्ष्मीश्रुतीनां शयनं ऋषीणां सहकुर्माणं वसिष्ठगोत्रस्य वेंकट सोमराजुनां शिल्पानां दियानां अर्जुनं सहकुर्माणं श्रीवत्सगोत्रस्य अश्विनी पावनास्य श्रीनारेड्डिनामस्य रिया शेड्डिनामस्य सहकुर्माणं दशगोत्रस्य वेंकटेश्वरशिवं देववर्धनं सहकुर्माणं देवत्रगोत्रस्य जगन्मोहनरावनामस्य भावना साईवानसामस्य भारतनं सहकुर्माणं राजनगोत्रस्य श्री कल्याणं च सुधारणं श्री वैष्णवं सहकुर्माणं कोणारगोत्रस्य दुर्गा प्रसादनामस्य सुब्बलक्ष्मी यशवंत वेंकट साईकुमारं च श्यामिला गौरीप्रियाणं सहकुर्माणं सुवर्णगोत्रस्य अग्निमित्रस्य तीनामस्य आरुष्यं च ज्ञानेश्वरं च रत्नमारणं सहकुर्माणं हरिगोत्रस्य अरुणकुमारं च भगवतानं च गुणादेनं च गुणवर्धनं च प्रमोदनं सहकुर्माणं हरिगोत्रस्य अनुकुमारं च सत्य सतनं दीक्षानं च वंचिकरं चन्द्रकराणं सहकुर्माणं चरकुलगोत्रस्य मोहनरेड्डं श्री अभिनेत्रं च श्री लक्ष्मणं राजारेड्डं श्री लक्ष्मणं च राजारेड्डं सहकुर्माणं कंदलगोत्रस्य रविगोणं च मंगमानं च ऐरंगोणं तरसनं सहकुर्माणं श्रीचट्टगोत्रस्य श्रीचट्टगोत्रस्य वेंकटगोत्रस्य कार्तिकायस्य मध्यमानस्य महालक्ष्मी साईगोत्रस्य श्रीनिवासगोत्रस्य सहकुर्माणं कापलागोत्रस्य राणीनां हनुमानकृष्णानां गंगावनस्य श्रीकरणास्य मुरळीनां ज्योत्सनां सहकुर्माणं श्रीरामगोत्रस्य राधाकृष्णानां ममतां दीपट्टानां वैजनांस्य वेंकटरामांस्य लीलानां सहकुर्माणं श्रीगोत्रस्य श्रीकान्तांस्य ममतां श्रेयानांस्य मुकुन्दं आराधनां सहकुर्माणं कौंडिन्यगोत्रस्य श्रीनिवासकृष्णकुमारस्य हृषिकेशं श्रीलक्ष्मणस्य रवीनांस्य अभिगणेन सहकुर्माणं रेसलगोत्रस्य चन्द्रशेखररेड्डांस्य महाजनांस्य साईकृष्णरेड्डांस्य वज्रमानं सहकुर्माणं भारतीयगोत्रस्य पल्लयनामस्य हेमलतानामस्य सिद्धार्थसायचन्द्रानामस्य भार्गवनामस्य चारुभाषणं सूर्यदेवनं सहकुर्माणं
कौण्डिन्यवर्गस्य श्रीधरवर्णस्य ललितानाम्यस्य हर्षवर्धनाम्यस्य प्रणयनं सहकुटुम्बानां यदिशट्टवर्गस्य प्रभाकरेणाम्यस्य वानशरणाम्यस्य नाग ईश्वरेण सहकुटुम्बानां कौण्डिन्यवर्गस्य नरसिंहस्य मित्रणांस्य लक्ष्मीवर्गस्य गीतानाम्यस्य वेदानाम्यस्य आराध्यानां सहकुटुम्बानां फलवल्लभवर्गस्य विट्ल वेङ्कटेश्वरनाम्यस्य वेङ्कटरत्नाम्यस्य रमेशं सहकुटुम्बानां जनार्दनवर्गस्य श्रीनिवासनाम्यस्य पूर्णिमानाम्यस्य राहुलनाथ रमेशनां सहकुटुम्बानां बलचक्रवर्गस्य वेङ्कटेश्वरनाम्यस्य लक्ष्मीनाम्यस्य वेङ्कटसायिचन्द्रनां सहकुटुम्बानां मणखरवर्गस्य विजयकुमारस्य लक्ष्मीनाम्यस्य विजयकुमारस्य नागलक्ष्मी संतोषकुमार नागलक्ष्मीनाम्यस्य संतोषकुमारनाम्यस्य साम्य श्रेयानाम्यस्य साईकिरणांस्य राजेश्वरनां सहकुटुम्बानां कोटकवर्गस्य नागराजनांस्य इष्टवर्णस्य विनीतनाम्यस्य अक्षतनांस्य रामानंद सहकुटुम्बानां निकादिलवर्गस्य क्रीडादिलवर्गस्य श्रीनिवासनां सत्यवर्गस्य निर्लक्ष्यनाम्यस्य आदित्यनाम्यस्य पार्थसारथीनां सहकुटुम्बानां कौण्डिन्यवर्गस्य सुनीलनाम्यस्य श्रीकरनाम्यस्य धीरजनाम्यस्य अंजनानां सहकुटुम्बानां प्रकटवर्गस्य विजयगोपालनाम्यस्य लक्ष्मीकुमारनाम्यस्य शरत्चन्द्रनाम्यस्य भास्यानाम्यस्य सिद्धानन्दजयचन्द्रनां सहकुटुम्बानां सुतीष्ठसूर्यगोत्रस्य नागभूषणनाम्यस्य ललितानाम्यस्य वीरेन्द्रनाम्यस्य मनषण्णाश्वत्थनाम्यस्य आद्यानन्दयाचन्द्रं सहकुटुम्बानां वेगवत्रस्य कुमारनाम्यस्य प्रशान्तनां विजयकुमारनाम्यस्य वेङ्कटरमणं सानन्दम्मनं सहकुटुम्बानां सैगुमगोत्रस्य मधुसूदनाम्यस्य पद्मावतीनाम्यस्य हरिप्रसन्नाम्यस्य मञ्जनाम्यस्य करुणानाम्यस्य चन्द्रप्रकाशगोपनाथेन देवीजानां सहकुटुम्बानां भैरवागोत्रस्य अमरेन्द्रगतिनाम्यस्य लिङ्गारनाम्यस्य वसुमतीनाम्यस्य विजयवात्सल्यनाम्यस्य हरिप्रियाणां तन्वीरनाम्यस्य मन्दिरेणां सहकुटुम्बानां यदिशट्टवर्गस्य किरणकुमारनाम्यस्य माधवनाम्यस्य चिन्मयायतनस्य लिङ्गानां सुभद्राणां सहकुटुम्बानां बालकागोत्रस्य लिङ्गानाम्यस्य लावण्यानां सजनानां मणिहासनं सहकुटुम्बानां चण्डीश्वरगोत्रस्य विवेकानन्दस्य लीलावतीनाम्यस्य विक्रमनाम्यस्य पद्मनाम्यस्य मनश्रीनाम्यस्य हर्षेणां सहकुटुम्बानां वैणवगोत्रस्य माधवेनां सहकुटुम्बानां कराडिगोत्रस्य शेखरचरणितदीक्षणं सहकुटुम्बानां कपिलमहर्षिगोत्रस्य राजेश्वरनाम्यस्य पुष्पानाम्यस्य अभिषेकं सुदीप्यानां सहकुटुम्बानां आतयगोत्रस्य वेङ्कटगोपाल कृष्णमूर्ति मृत्युवारसुन्दरनाम्यस्य वेङ्कटसूर्यस्त्रां सुवर्णनाम्यस्य एयाहरिप्रियाणां सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीनिवासनाम्यस्य बालचन्द्र लक्ष्मीकानाम्यस्य नितीशनाम्यस्य ऋतिकानां सहकुटुम्बानां भार्गवगोत्रस्य वंशीविष्णुललितानां सहकुटुम्बानां कसुगोत्रस्य वट्टाभिरामनाम्यस्य बालसरस्वतीनाम्यस्य रविकुमारनाम्यस्य लक्ष्मीनां सयुक्तराणां सहकुटुम्बानां वेदलगोत्रस्य श्रेयचन्द्रगोत्रस्य नरसयानांस्य ललितानांस्य वर्णकुमारनाम्यस्य तरुणांस्य वन्दनानां सहकुटुम्बानां अक्षेन्द्रगोत्रस्य सुब्रह्मण्यनाम्यस्य पल्लवनाम्यस्य अभीषणाम्यस्य दायशरणाम्यस्य सहकुटुम्बानां मनोहरगोत्रस्य श्रीनिवासनाम्यस्य दिव्यानाम्यस्य वसुदेवानां सहकुटुम्बानां चण्डीश्वरगोत्रस्य अशोकनाम्यस्य प्रेमानन्दस्य राहुलनाम्यस्य राकेशनां श्यामलानाम्यस्य निर्मलकुमारनाम्यस्य दिवाकरनाम्यस्य अनितानां सहकुटुम्बानां बसवेश्वरगोत्रस्य रमेशकुमारनाम्यस्य सुवर्णानाम्यस्य कार्तिकनां सहकुटुम्बानां सुन्दरगोत्रस्य अक्षेन्द्रगोत्रस्य सुब्रह्मण्यनाम्यस्य पल्लवीनाम्यस्य नव्यशनां साईशरणां सहकुटुम्बानां विनुकरगोत्रस्य
श्रीनिवासं दिव्यानंद वंदेनं सर्वप्रमाण चंडेश्वरवर्गस्य अशोकनामस्य प्रेमादनं राहुलं राकेशं श्यामलानंदस्य निर्मलाकुमारानंदस्य दिवाकर्मणस्य वितरणं सहकुटुम्बानां भगवेश्वरवर्गस्य रमेश कुमारानंदस्य सुवर्णानंदस्य कार्तिकेयनंदस्य जयब्रह्मा जन्मदिनवर्गस्य कृष्णानंदस्य निर्मलानंदस्य शिवानंदस्य जयब्रह्मानं मातयवत्रस्य आदित्यनंदस्य निहारिकानंदस्य जयब्रह्मानं रमेश कुमारानंदस्य आदित्यनंदस्य आदित्यनंदस्य निहारिकानंदस्य जयब्रह्मा शेखरवर्गस्य श्रीधरनामस्य प्रसन्नस्य नंदश्रीनंदस्य जयशेषं जयब्रह्मा सोलवर्गस्य महेंद्रनामस्य भवानंदस्य निहारानंदस्य साईशरणंदस्य मनोजनंदस्य मल्लिकार्जुनंदस्य वर्धनंदस्य जयब्रह्मानं कौशिकवर्गस्य आलोककुमारानंदस्य संगीतकुमारानंदस्य हिमालयनंदस्य दिव्यांशनंदस्य जयब्रह्मानं देवतवर्गस्य सूर्यकुमारानंदस्य विजयनंदस्य महाजनंदस्य जयब्रह्मानंदस्य जयब्रह्मस्य बालनंदस्य आनंदराजस्य सौजन्यनंदस्य धनुश्रीलक्षणं अमृतश्रीलक्षणं जयब्रह्मानं आदिगोपालं गोत्रस्य वेंकटस्वामिनंदस्य पद्मावतनंदस्य नित्यश्रीनंदस्य आदित्यं संयमानंदस्य एकप्पनं जयब्रह्मानं अनन्तश्वरस्य रत्नं रजेश्वरं जयब्रह्मा अक्षिन्द्रभोगस्य नरसिंहरावणंदस्य रत्नंदस्य लक्ष्मीकान्तंदस्य हेमन्तंदस्य लक्ष्मीनंदस्य साईशारदानंदस्य जयब्रह्मानं विद्वेकुलगोत्रस्य वेंकटेशंदस्य श्रीदेवीनंदस्य मन्वितानंदस्य जयब्रह्मानं ऋतुलगोत्रस्य राघवेश्वरानंदस्य रमादेवीनंदस्य रविकृष्णंदस्य देहादेवीनंदस्य दैन्यनागसायिश्रीनंदस्य जयब्रह्मानं रोहितकुलगोत्रस्य वेणुवादनंदस्य मोहिनीशान्तिनंदस्य नित्यसायिश्रीनंदस्य चैत्रसायिश्रीनंदस्य जयब्रह्मानं अनन्तशिवगोत्रस्य श्रीनिवासरामस्य मन्दिरानंदस्य जयकृष्णानंदस्य अख्यानंदस्य जयब्रह्मानं अनन्तशवर्षस्य निखिलनंदस्य जयब्रह्मानं पालकुलगोत्रस्य महेन्द्ररेड्डनंदस्य गीतानंदस्य सिद्धिकरेड्डनंदस्य जयब्रह्मा चण्डगोत्रस्य रवीनंदस्य राधिकानंदस्य अविनाशनंदस्य वीरस्वामिनंदस्य लक्ष्मीनंदस्य जयब्रह्मानं शिवगोत्रस्य शंकरराजुनंदस्य शैलजानंदस्य ओंकारनंदस्य शिवानंदस्य जयब्रह्मानं पुनिकलगोत्रस्य वेंकटनारायणनंदस्य सतीसागरनंदस्य येतिराजनंदस्य श्रीनिवासनंदस्य महेनंदस्य जयब्रह्मानं वेणुपालगोत्रस्य कोटवीर वेंकट सत्यनारायणनंदस्य श्रीलक्ष्मीनंदस्य साई दुर्गाप्रसादनंदस्य वेंकटतेजानंदस्य जयब्रह्मानं मार्कण्डेयगोत्रस्य वीरवेंकट वरप्रसादनंदस्य नागजगदीश्वरनंदस्य लावण्यनंदस्य सत्यवतीनंदस्य जयब्रह्मानं गार्गीगोत्रस्य रामारावणंदस्य उमावतीनंदस्य सुरेशनंदस्य अर्चनंदस्य हरीशनंदस्य स्वातिनंदस्य मनस्वीनंदस्य हिरण्यनंदस्य श्रीनिधिनंदस्य दिनेशनंदस्य जयब्रह्मानं वसुबरेड्डिगोत्रस्य अरुणकुमारनंदस्य हारिकानंदस्य सरोजिनीदेवनंदस्य जयब्रह्मानं वरलक्ष्मीगोत्रस्य गंगाधरनंदस्य वसन्तकुमारानंदस्य देवी संयुक्तानंदस्य जयब्रह्मानं कौण्डिन्यमहर्षिगोत्रस्य अमरराजनंदस्य नीलिमानंदस्य नित्यानंदस्य जयब्रह्मानं रासभगोत्रस्य लक्ष्मीकुमारानंदस्य सतीशनंदस्य जगललितानंदस्य सहकुटुम्बानां ब्रह्मचारिगोत्रस्य बालराजस्य रचितानंदस्य अक्षितानंदस्य गायत्रीनंदस्य जयब्रह्मानं मार्कण्डेयगोत्रस्य महेश्वरानंदस्य श्रीनाथानंदस्य रोहितनंदस्य जयब्रह्मानं वसुबरेड्डिगोत्रस्य विश्वनाथनंदस्य गोपानंदस्य अनुप्रियनंदस्य वर्धनंदस्य नागचंद्रनंदस्य अजयकुमारनंदस्य रघुनाथगोत्रस्य वेंकटेशंदस्य वरदनंदस्य विजयनंदस्य निखिलनंदस्य विकासनंदस्य जयब्रह्मानं पुण्यश्रीगोत्रस्य हरिनाथनंदस्य परमेश्वरिनंदस्य वेंकटहंसितानंदस्य रोहितश्री वेंकटाचलनंदस्य जयब्रह्मानं मंदिरेडवर्गस्य नरसिंहनंदस्य नवीननंदस्य विजयकुमारनंदस्य हेमन्तकुमारनंदस्य अच्युतानंदस्य जयब्रह्मानं अखिलवर्गस्य शंकरनंदस्य नवीननंदस्य जयब्रह्मानं औंडिन्यवर्गस्य पल्लवेन सिंधुनंदस्य शत्रुघ्नानंदस्य चतुर्वेदनंदस्य हेतुव्रतसुंदरनंदस्य शत्रुघ्नानंदस्य वासुदेवनंदस्य सतीशनंदस्य ऋतुनंदस्य
सर्वणिनम्यस्य हर्दस्य भायिणं सर्वप्रमाणं कौटिनिवर्धस्य प्रतापनामस्य विष्णुनस्य रम्यानस्य चतुर्वेदनम्यस्य हे त्रिवरसुन्दरिणं सर्वब्रह्मण्य सर्वभद्रस्य गङ्गाधरानस्य माधवनं साईश्रीयानं सर्वब्रह्मणं कौटिनिवर्धस्य पार्वतनस्य पारिजातनस्य वेङ्कटेशनस्य मन्दिरनस्य लक्ष्मणस्य सर्वब्रह्मणं वृक्षमहाजीवत्रस्य तत्त्वनन्दस्य उमादेवनस्य वरुणकुमारं दिव्यानन्द आद्यानन्दस्य यवानन्द सर्वब्रह्मणं गौणमहाजीवत्रस्य तकवासं चन्द्रकरानन्दस्य विष्णुवर्धनं धर्मकं सहस्रनं सर्वब्रह्मणं